श्रीमते रामानुजाय नमः। नवप्रणवशोभितं नवकषायखण्डाम्बरं त्रिदण्डपरिमण्डितं त्रिविधतत्त्वनिर्वाहकं दयाञ्चितदृगञ्जलं दलितवादिवाग्वैभवं शमादिगुणसागरं शरणमेमि रामानुजं। सर्वेभ्यो नमो नमः। आशासे यत् सर्वेपि कुशलिनः सन्ति। अद्य भवन्तः जानन्ति एव यत् प्रत्येकम् अमावास्यायां पूर्णिमायां च इयं सभा आयोज्यते वाक्कौशलवर्धनरूपत्वेन बुद्धिकौशलवर्धनरूपत्वेन च। किन्तु अस्यां पूर्णिमायाम् इदं वैशिष्ट्यं वर्तते यत् पूर्णिमा तु अस्ति, परन्तु गुरुपूर्णिमा विशेषिका इयं पूर्णिमा वर्तते। अतः अस्यां पूर्णिमायां किञ्चित् विशेषरूपेण इयं सभा आयोज्येत इति धिया इयं सभा सम्प्रति आयोज्यमाना वर्तते। कार्यक्रमस्य शुभारम्भहेतोः श्रीमन्तः तत्र ऋग्वेदमङ्गलाचरणाय श्रीमन्तः मदनमोहनमिश्र महाभागाः विनिवेद्यन्ते। यत्र आगत्य ऋक् मन्त्रद्वारा मङ्गलाचरणं कुर्युः श्रीमन्तः मदनमोहनमिश्र महाभागाः। ओम श्री गुरुभ्यो नमः। हरि ओम। गणानां त्वा गणपतिं भवामहे कविं कवीनामुपमश्रवस्तमं ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पदानस्कण्वन्नोतिभिस्तेदसादनम् श्रीगणाधिपतये नमः। ओम प्रणो देवी सरस्वती वाजेभिर्वाजिनीवते तेनाह वेत्र्यवतु श्रीमहासरस्वत्यै नमः। ओम गणानां त्वा गणपतिं हवामहे कविं गणपतिं त्वा गणपतिं हवामहे गणपतिं त्वा गणपतिं हवामहे गणपतिमिति हवामहे गणपतिं हवामहे कविं हवामहे गणपतिमिति गणपतिं हवामहे कविं हवामहे कविं हवामहे कविं कवीनां कविं हवामहे कविं कवीनां पमस्रवस्तमं कवीनां पमस्रवस्तमं कवीनां पमस्रवस्तमं कवीनां पमस्रवस्तमं उपमस्रवस्तमैके उपमस्रवः तमम् ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजं ब्रह्मणां हवामहे ब्रह्मणां ज्येष्ठराजं ब्रह्मणः ज्येष्ठराजमिति ज्येष्ठराजं ब्रह्मणां ज्येष्ठराजमसि ब्रह्मणस्पदे ब्रह्मणस्पदे। हरि ओम। धन्यवादाः श्रीमद्भ्यः मदनमोहनझा मिश्र महाभागेभ्यः। इदानीं शुक्लयजुर्वेद मङ्गलचरणाय श्रीमन्तः पवनखनाल महाभागाः विनिवेद्यन्ते। शुक्लयजुर्वेदीय मंत्रद्वारा मङ्गलचरणं विदधातु इति। हरिः ओम्। हरिः ओम्। चिदनेन चिदनमय जन्तदेवास्तानि धर्माणि प्रथमान्यासन्न ते हनकं महिमानः सचन्तचित्रपूर्वे श्राद्धाः सन्ति देवाः। अथ गणपाठः। हरिः ओम्। चिदनेन चिदनमय जन्त चिदनेन चिदनमय जन्त
जितनमय जन्ता जितनमय जन्ता देवा देवा अयजन्ता जितनमय जन्ता देवाः अयजन्त देवा देवा अयजन्त देवास्तानि तानि देवा अयजन्त देवास्तानि देवास्तानि तानि देवा देवास्तानि धर्माणि तानि देवा देवास्तानि धर्माणि तानि धर्माणि तानि धर्माणि प्रथमानि धर्माणि तानि धर्माणि प्रथमानि धर्माणि प्रथमानि धर्माणि प्रथमान्यासन्नासन् प्रथमानि धर्माणि प्रथमान्यासन्ना प्रथमान्यासन्नासन् प्रथमानि प्रथमान्यासन्ना आसन्नित्यासन्ना ते हते ते हते ते हनाकन्नाकगुंहते ते हनाकम्मा हनाकन्नाकगुंहनाकं महिमानो नाकगुं अहनाकं महिमानः नाकं महिमानो नाकन्नाकं महिमानः सचन्त महिमानो नाकन्नाकं महिमानः सचन्त महिमानः सचन्त महिमानो सचन्त चित्र सचन्त महिमानो महिमानः सचन्त चित्र सचन्त चित्र पूर्वे चित्र सचन्त चित्र पूर्वे चित्र पूर्वे साध्याः पूर्वे चित्र पूर्वे साध्याः पूर्वे साध्याः पूर्वे साध्याः सन्ति साध्याः पूर्वे साध्याः सन्ति साध्याः सन्ति देवा सन्ति साध्याः सन्ति देवाः सन्ति देवा सन्ति देवाः देवा इति देवाः हरिः ओम्। धन्यवादाः पवनखनालमहोदयेभ्यः। इदानीं सामन्त्रैः मङ्गलचरणाय श्रीमन्तः पवनभण्डारी महाभागाः विनिवेद्यन्ते। यत्र आगत्य सामगानैः मङ्गलाचरणं विदधातु इति। ते सन्ति वा इदानीम्? ॐ अस्मद्गुरुभ्यो नमः। अस्मत्परमगुरुभ्यो नमः। श्रीमते रामानुजाय नमः। ॐ नीलोत्पलकलाभासस्य दोहयाननः अक्षमालान्वितो दक्षे वामेकं मुदरस्मृतः। ॐ भूर्भुवस्वाहा तत्सा पितृवरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। ॐ तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः दायो आवकानाया सरस्वती
वाजे भिर्वा दीनाय वाजे यज्ञां वा रामे कृष्ण विचक्रामाये प्रायधाये दधाय पादां समोय धावा ए सुले ओम नमः सामवेदाय नमो नमः। धन्यवादाः पवनभण्डारी महाभागेभ्यः। इदानीं लौकिकमङ्गलचरणाय सुश्री सौभाग्यलक्ष्मीः विनिवेद्यते यत् सा अत्र लक्ष्मण जी आपका म्यूट है, आपका वो आवाज नहीं आ रहा है आपके। क्षम्यतां। धन्यवादाः पवनभण्डारी महाभागेभ्यः। इदानीं लौकिकमङ्गलचरणाय सुश्री सौभाग्यलक्ष्मीः विनिवेद्यते यत् सा अत्र आगत्य लौकिकं मङ्गलाचरणं कुर्यात्। ओम श्री परमात्मने नमः। रविरुद्रपितमविष्णुनुतं हरिचन्दनकुङ्कुमपङ्कयुतं मुनिपुरुषगजेन्द्रसमायुतं तव नौमि सरस्वती पादयुगम् शशिशोध्यसुधामयुतं सरगम्बरबिम्बसुन्दरं बहुमनोहरकान्तियुतं तव नौमि सरस्वती पादयुगम् कनकाब्जविभूषितभीतियुतं भावभावविभावविभेदपदं प्रभुचित्तसमाहितु साधुपदं तव नौमि सरस्वती पादयुगम् भवसागरं प्रतिपादितसन्ततिकारमिदं विमलादिकशोध्यविशोध्यफलं तव नौमि सरस्वती पादयुगम् मतिहीनजनाश्रय सकलागमभाषितभिन्नपदं परिदूरितविस्मरणीयभवं तव नौमि सरस्वती पादयुक्तम् मतिहीनजनाश्रयपारमिदं सकलागमभाषितभिन्नपदं परिपूर्णविस्मरणीयभवं तव नौमि सरस्वती पादयुगम् परिपूर्णमनोरथधारिणीं परमार्थविचारविवेकविधिं सुरयोषितसेवितपादं तव नौमि सरस्वती पादयुगम् सुरमौलिमणियुतेषुभरं विषयादि महावतां
हारं निजकान्ति विलोमित तव नौमि सरस्वती पादयुगम् गुणगौरवगर्भितसत्यपदम् कमलोदर कोमलचारुतरम् तव नौमि सरस्वती पादयुगम् तव नौमि सरस्वती पादयुगम् नौमि सरस्वती पादयुगम् ओम महासरस्वती देवी नमः। बहुशः धन्यवादाः श्रीमतीभ्यः सौभाग्यलक्ष्मीभ्यः। इदानीं मङ्गलाचरणानन्तरम् अयं कार्यक्रमः अग्रेसरन् भवन् सर्वप्रथम श्रीमन्तः दिल्ली विश्वविद्यालयतः कृत PhD महाभागाः श्रीमद्भगवद्गीतायाः तात्पर्यचन्द्रटीकायाम् इयं च टीका कठिनतमा टीका इति सुख्याता एव वर्तते। तस्यामपि टीकायां विहित PhD काः श्रीमन्तः यतिराजसाप्कोटा महाभागाः सन्ति। ते अध्यक्षपदम् अलङ्कुर्वन्तु इति कामये श्रीमन्तः यतिराजसाप्कोटा महाभागाः। ततः परं विशिष्टातिथिरूपेण श्रीमन्तः अनुरागत्रिपाठी महाभागाः अत्र अस्मान् आप्लावयन्तु इति श्रीमन्तः अनुरागत्रिपाठी महाभागाः। तदनन्तरं वेदविभूषण आचार्य श्री रामचंद्र रेग्मी महाभागाः ते सारस्वततिथिपदम् अलङ्कुर्वन्तु इति प्रार्थये श्रीमन्तः रामचंद्र रेग्मी महाभागाः। इदानीम् अहं श्रीमन्तं यतिराजसाप्कोटा महाभागान् विनिवेदयामि यत् किञ्चित् आशीर्वचोभिः अस्मान् आप्लावयन्तु। ततः परम् अयं कार्यक्रमः अग्रे सरिष्यति इति। श्रीमन्तः यतिराजसाप्कोटा महाभागाः। जय श्रीमन्नारायण। जय श्री नमो नमः। अद्य महत् सौभाग्यस्य विषयोऽयं यत् अस्यां तत्र सभायाः विशेषत्वेन बहवः तत्र प्रस्तुताः कवयः इति सन्ति इति अहं श्रुतवान्। अद्य गुरुपूर्णिमा इति तिथि वर्तते। वस्तुतः गुरु विना अस्माकं जीवनं व्यर्थमेव भवति। उच्यते गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुसाक्षात् परब्रह्म तस्मै श्री गुरवे नमः। गुरु एव ब्रह्मा गुरुरेव विष्णुः गुरुरेव महेश्वरः इति वर्तते। गुरुः ब्रह्मा ब्रह्मरूपेण ज्ञानसृष्टिं विदधाति। एवं च तद् यत् प्रदत्तं शिष्याय प्रदत्तं ज्ञानमेव विष्णुरूपेण तस्य क्रियान्वयनं वा आचार्य कथं योजनीयम् इति तत् पुनः योजयति, परिपालनं करोति। तस्य अहङ्कारं वा तस्य क्वचित् विस्मृतं भवति वा तद्विषयेषु कथं वा कर्तव्यमिति परितः रूपेण पालयति। तथा कर्तव्यसत्यामपि कथञ्चित् तत्र अहङ्कारं वा किमपि विकृतिम् आगच्छति चेत् तस्य महेश्वररूपेण पुनः तम् अन्धकारं पुनः आगतम् अहङ्कारं वा तं पुनः नष्टं करोति। तथा भूतं गुरुं सर्वेपि अत्र ध्यात्वा संस्कृतभाषायाः प्रचारार्थं वा छात्राणां कल्याणाय श्रीरामानुज संस्कृतस्वाध्यायकेन्द्रद्वारा सञ्चालिता इयं गोष्ठी छात्राणाम् उपकाराय संस्कृतस्य उत्थानाय भवेत् इति अहं सर्वदा कामये। एवं च भवद्भ्यो सर्वेभ्यो
कृष्णं वन्दे जगद्गुरुमिति उच्यते। वस्तुतः भगवान् एव जगद्गुरु वर्तते। तत् परम्परारूपेण एकेषामपि ये गुरवः सन्ति तेषां सर्वे नमन् कुर्वन् भवन्तः अग्रे गच्छन्तु इति अहं कामये। अस्तु, अहं मम वाणी अत्रैव विरमामि। कथञ्चित् अत्र बहवः जिज्ञासवः छात्राः तत्र वक्तुं कामयन्ति, अतः मम वाणी अत्र विरमामि। अग्रे गच्छन्ताम्। जय श्रीमन्नारायण। जय श्रीमन्नारायण। धन्यवादाः श्रीमद्भ्यः यतिराजवर्य महाभागेभ्यः। इदानीम् अहं प्रार्थये श्रीमन्तं रामचन्द्र रेग्मी महाभागं प्रति यत् ते स्ववाक्वचोभिः स्ववाक् रत्नैः अस्मान् आप्लावयन्तु इति श्रीमन्तः रामचन्द्र रेग्मी महाभागाः। ॐ रघुकुलतिलक श्री जानकीनाथ भक्तं कमलनयन शूरे पादपद्माब्जभृङ्गं बुधवर बहुमान्ये राघवाचार्यवर्ये विनिहितमनसन्तं श्रीधरार्यं भजामि। शुश्रूषा बलरामसूरिपदयो श्रीरङ्गसूक्तिप्रदा विद्वद्भागवतार्यदेशिककृपा ज्ञानक्रिया पोषणी यस्य श्री रघुनाथ योगी करुणा ज्ञानक्रिया वर्धिनी वन्दे श्रीकमलं परं च नयनं तं सूरिचर्यं गुरुं। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सर्वेभ्यो जय श्रीमन्नारायण। प्रथमम् अत्र उपस्थितान् गुरुजनान् प्रणौमि। तदनु ये मम मित्राणि सन्ति अथवा अन्ये समवयस्काः सन्ति सर्वान् अभिवादे। अद्य श्री गुरुपूर्णिमायाः दिवसः वर्तते। गुरुपूर्णिमा अर्थात् यद्यपि गुरूणां स्तुतिः पूजनं च प्रतिदिनं कर्तव्यम् अस्माभिः, तथापि अद्य विशेषरूपेण गुरुपूजनं क्रियते, अतः गुरुपूर्णिमा इति अस्माभिः मन्यते। अस्मिन्नेव प्रसङ्गे स्वामी श्री रामानुज संस्कृताध्ययन केन्द्रेण आयोजितायां अस्यां संगोष्ठ्यां यत्किमपि गुरोः विषये वक्तव्यमस्ति तत् वदामि। अस्य कृते अनुजः श्री लक्ष्मणरामानुजदासः धन्यवादस्य पात्रो भवति। अस्तु, गुरोः महत्त्वं कियत् वर्तते इति तु वयं सर्वेपि जानीमः एव। गुरुं विना न किमपि न कोऽपि कस्यचिदपि क्षेत्रे अग्रे गन्तुं शक्नोति। वयं सञ्चारे किमपि क्षेत्रं पश्यामः, सर्वत्र गुरोः आवश्यकता भवति। अत्र भारतवर्षे स्यात् अन्यत्र विदेशेषु वा स्यात् गुरोः आवश्यकता तु भवत्येव। गुरोः आवश्यकता यदि वयं पश्यामश्चेत् आबालादेव भवति। यदा बालः जनिं लभते तदनुगुणमेव सः तस्य शिक्षा प्रारभते। सः कस्यापि बालस्य प्रथमा गुरुरूपा भवति तस्य माता एव प्रथमगुरुः इति कथ्यते। किमपि यदि बालः शिक्ष्यते प्रथमं तर्हि स्वमातुः एव ज्ञानं लभते। तदनु तत्तक्षेत्रेषु अन्ये गुरवः प्राप्यन्ते। अतः सर्वेषु क्षेत्रेषु गुरोः आवश्यकता भवति। तस्मात् अस्माभिः ज्ञातव्यं यत् यथा सर्वेषु क्षेत्रेषु गुरुः आवश्यकता भवति, तथैव अस्माकं जीवनस्य यत् परमोद्देश्यं वर्तते। वयं मनुष्याः मनुष्ययोनिं लब्धवन्तः। अस्माकं परमोद्देश्यं किम् इति चेत् सर्वेपि जानन्ति एव, अस्माकं परमोद्देश्यं मोक्षः एव वर्तते। यदि कश्चन जनः मोक्षं प्राप्नोति तर्हि तस्य जीवनं सफलं भवति। तस्य मोक्षस्य प्राप्तये तु गुरोः अतीव आवश्यकता भवति। शास्त्रे उक्तं च ज्ञानेन विना मुक्तिः न सम्भवा। तद् ज्ञानं कुतः प्राप्यते चेत् गुरोः एव प्राप्तुम् अस्माभिः शक्यते।
उक्तं च श्रीमद्भगवद्गीतायां तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः इति। गुरोः समीपं गत्वा विनयपूर्वकं प्रणिपातपूर्वकं यदि अस्माभिः जिज्ञासा स्थाप्यते, अस्माभिः भगवद्विषयिकी जिज्ञासा अथवा आत्मविषयिकी जिज्ञासा यदि काचनापि जिज्ञासा अस्माभिः स्थाप्यते चेत् उपदेक्ष्यन्ति ते ज्ञानं, ते तत्त्वदर्शिनः गुरवः अस्मभ्यं ज्ञानं प्रयच्छन्ति। पुनः तस्य ज्ञानस्य साहाय्येन एव वयं मोक्षं प्राप्तुं समर्थाः भवामः। तस्मात् गुरोः अतीव महत्त्वं वर्तते। तत्र यदि वयं पश्यामश्चेत् प्राचीनकाले या स्थितिः आसीत् तस्य अपेक्षया अधुना समये स्थितिः भिन्ना वर्तते गुरुशिष्ययोः मध्ये। यदि वयं शास्त्रं पश्यामश्चेत्, यतोहि शास्त्रमेव सर्वेषु विषयेषु प्रमाणं भवति, यदि शास्त्रं पश्यामश्चेत् शास्त्रस्य आज्ञा वर्तते यत् गुरुशिष्ययोः एकः सम्बन्धः भवितव्यः। केवलं नाम यथा अधुना काले गुरुशिष्ययोः कथने एव सम्बन्धः वर्तते तथा सम्बन्धः नास्ति। गुरवः वेतनाय पाठयन्ति, शिष्याः अपि एवमेव पठितव्यमेव इति गत्वा विद्यालयादिकं गत्वा पठन्ति। तत्र गुरुशिष्ययोः प्रगाढः सम्बन्धः न भवति। ईदृशी स्थितिः समागता अधुना काले, यतः तत्र आङ्ग्लाः अत्र स्वराज्यं कृतवन्तः 200 वर्षं यावत्, तेन कारणेन एव एषा स्थितिः समागता। किन्तु शास्त्रस्य यदि विचारं कुर्मश्चेत् शास्त्रस्य आज्ञा आसीत् यथा पिता पुत्रयोः सम्बन्धः भवति किल, प्रगाढसम्बन्धः, यः नाम सम्बन्धः नाम विच्छिन्नः भवितुं न शक्नोति। पिता पिता एव भवति आजीवनं, पुत्रः पुत्रम् एव भवति। तथैव गुरुशिष्ययोः सम्बन्धः अपि यदि कश्चन गुरुः अस्माकं वर्तते तर्हि सः गुरुः नाम आजीवनं भवति, तस्सः सम्बन्धः विच्छिन्नः भवितुं न शक्नोति। तथा सम्बन्धेन भाव्यं गुरुशिष्ययोः। पुनश्च तत्र बहूनि कर्तव्यानि वर्तन्ते। शिष्येण कथं भाव्यं, गुरुं प्रति कीदृशी भावना स्थापितव्या इति नाम बहवः नियमाः वर्तन्ते। तत्र अहम् एकं विषयं वदामि, समर्पणस्य भावना इति। स एव शिष्यः उत्तमः शिष्यः भवति यः गुरुं प्रति समर्पितः भवति। नाम केवलं स्वार्थसिद्धये एव गुरुं मन्यते, तादृशः शिष्यः नास्ति। नाम पूर्णरूपेण यः समर्पितः वर्तते, गुरुणा उक्तं चेत् मम कृते तदेव सर्वम् इति यः चिन्तयति सः उत्तमः शिष्यः भवति। तथा समर्पणभावनया एव यत् रहस्ययुक्तं ज्ञानं भवति तत् वयं प्राप्तुं शक्नुमः। भगवता श्रीकृष्णेन उक्तं च, श्रद्धावान् लभते ज्ञानं तत्परः संयतेन्द्रियैः। ज्ञानप्राप्तये श्रद्धायाः आवश्यकता भवति, गुरुं प्रति विद्यां प्रति च। तादृशः सम्बन्धः भवेत् गुरुशिष्ययोः। पुनश्च छात्राणाम् अपि कर्तव्यं भवति यत् छात्रमिति वयं पदमेव द्रष्टुं शक्नुमः। छात्रमिति पदस्य कः अर्थः इति अस्माभिः चिन्तनीयः। तस्य छात्रः इति पदस्य विग्रहो भवति छत्रमिव आचरति, गुरोः दोषान् आच्छादयति इति सः छात्रः। नाम यथा छत्रं भवति किल, हिन्द्यां वयं छत्री इति कथयामः, तद्वदेव यः आच्छादनं करोति। किमाच्छादनं करोति चेत् गुरोः दोषान् आच्छादनं करोति। समाजे बहिः नाम दोषास्तु सर्वेषां भवन्ति, गुणाः अपि भवन्ति, दोषाः अपि भवन्ति, यथा वयं मनुष्याः। तस्मात् नाम गुरोः दोषान् समाजे न प्रकटयति, दोषाणाम् आच्छादनं करोति। तादृशः शिष्यः भवेत्। छात्राः तथा स्युः। एवं प्रकारेण यदि छात्रत्वम् अस्माभिः भवति अथवा शिष्यत्वं वा अस्मत्सु भवति, तदा एव गुरूणां कृपा भविष्यति। गुरुकृपया एव सर्वमपि साध्यते। यत् भौतिकं वस्तु अपि गुरुकृपया साधयितुं शक्नुमः, पारमार्थिकं वस्तु अपि गुरुकृपया साधयितुं शक्नुमः। अतः गुरोः महत्त्वं शब्देन वयं
व्याख्यातुं न शक्नुमः। तादृशं महत्त्वं गुरोः वर्तते इति उक्त्वा अहं स्ववाणीं विरन्तुम् इच्छामि। ततः पूर्वं पुनः एकवारं सर्वेभ्यः अत्र उपस्थितेभ्यः शुभकामनां प्रयच्छामि। यतः इयं प्रतिपूर्णिमायां वाग्वर्धिनी सभा केन्द्रेण आयोज्यते। नाम्ना एव वयं ज्ञातुं शक्नुमः वाग्वर्धिनी सभा इति। वाग्वर्धिनी अर्थात् स्वस्य वक्तृत्वकलायाः विकासं कर्तुं शक्नुमः वयं। वक्तृत्वकलायाः विकासाय कश्चन उपायः आवश्यकः भवति। यत् वयं हिन्द्यां कथयामः प्लेट्फार्म् इति माध्यमः अपेक्षितो भवति। तदर्थम् अयं माध्यमः केन्द्रेण आयोजिता सभा रूपः माध्यमः अतीव उपयुक्तः फलप्रदश्च वर्तते। तस्मात् सर्वेभ्यः शुभकामनाः। स्वस्य स्वस्य वक्तृत्वकलां विकसयन्तु। अद्य गुरुपूर्णिमा अस्ति, अतः गुरोः विषये ये केऽपि विचाराः भवतां पार्श्वे सन्ति तेषां प्रकटनं कुर्वन्तु इति उक्त्वा अहं स्ववाणीम् अत्रैव विरमामि। धन्यवादाः। धन्यवादाः श्रीमद्भ्यः। तत्र श्रीमद्भिः प्रतिपादितं यत् छात्रशब्दस्य को अर्थः, छात्राणां कः नियमः इत्यादिकम् अज्ञातविषयकाः वयम् आस्म। अस्मिन् विषये अहं क्षन्तव्यः। अस्माकं कार्यक्रमे केन्द्रीयसंस्कृतविश्वविद्यालये लखनौपरिसरे अध्यापकाः वैयाकरण शिरोमणयः आबाल्यकालात् ब्रह्मचारिव्रतधारिणः श्रीमन्तः गोविन्दपौडेलमहाभागाः तेपि अस्माकं मध्ये सन्ति। मया न दृष्टास्ते पूर्वम्, अतः अहं क्षन्तव्यः। अहं तान् प्रति विनिवेदयामि यत् किञ्चित् अत्र आगत्य अस्मान् आप्लावयन्तु। श्रीमन्तः गोविन्दपौडेलमहाभागाः। सम्यक् अस्ति। श्रूयते खलु? आमां श्रूयते स्वामी। अत्र सर्वेभ्यः नमोवाकान् प्रहिणोमि। कार्यक्रमस्यास्य अध्यक्षः आचार्यः श्रीमन्तः यतिराजवर्यः, अन्ये च अतिथयः। अस्य सर्वस्यापि कार्यकलापस्य निदानभूतः शास्त्रेषु कुर्वद्भूरि परिश्रमः श्रीमान् लक्ष्मणमहोदयः। सर्वानपि अभिनन्द्य भवद्भिः आयोज्यमानः अयं कार्यक्रमः बहुभ्यः कालेभ्यः प्रचलति इति अहं जानामि। शास्त्रेषु शास्त्रसंवर्धनाय संरक्षणाय च एतादृशाः कार्यक्रमाः अवश्यम् अनुष्ठेयाः। न केवलं कस्यचित् लाभः भवति न वा इति विचिन्तनम् अत्र कार्यम्, अपि तु इदम् अस्माकं दायित्वं, सर्वेषामपि भारतीयानाम् अस्माकम् इदं कर्तव्यम् इति मत्वा अस्माभिः प्रवर्तनीयं भवति। तत्र भवन्तः प्रवर्तन्ते इति विज्ञाय नितरां वयं मोदामहे। अद्य गुरुपूर्णिमा अस्ति। गुरोः महिमानं वक्तुं को वा उपस्थित प्रभवेत्। साक्षात् भगवान् नारायणः अपि यदा अवतरति चेत् सः साक्षात् वेदज्ञेयः, वेदवेद्यः, तथापि सः गुरोः सकाशं गत्वा एव वेदं पठति। जाके सहज श्वास श्रुतिचारी सोहरि पढ़ यः कौतुकभारी इति तत्र गोस्वामी तुलसीदासः वदति। सः अपि गुरोः महिमानं स्वकीयेन कर्तव्येन नितरां प्रकाशयति इति। गुरोः कश्चन महिमा अनितरसाधारणः विद्योतते इत्यत्र कस्यचिदपि विज्ञस्य भगवती सन्देहः भवति। भगवान् अस्ति न वा, ईश्वरः अस्ति न वा इत्यत्र बहवः दार्शनिकाः विवदन्ते। परन्तु गुरुरस्ति न वा, गुरोः माहात्म्यम् अस्ति न वा इत्यत्र कस्यचन अपि विदुषः विमतिः नास्ति इति। गुरोः तादृशः कश्चन विलक्षणः महिमा वर्तते। गुरोः महत्त्वं प्रकाशयितुमेव भगवान् हरिः शिष्याचार्य तनुद्वयं निरवचत्। स्वयमेव शिष्यः भूत्वा स्वयमेव च आचार्यः सन्
गुरोः महिमानं प्रकटयितुं भगवान् अपि अवततार श्रीनारायणरूपेण नररूपेण च। तत्र वयं कार्यं कुर्मः, तत्र हस्तद्वयं भवति खलु। एकेन हस्तेन कार्यं कर्तुं वयं न शक्नुमः, तथैव ईश्वरस्यापि हस्तद्वयमस्ति। एकः हस्तः शास्त्ररूपः, तत् तं शास्त्ररूपं हस्तं गुरुमुखेन सह प्रकटयति। आचार्याः तेषु अवसरेषु अवतीर्य शास्त्ररूपेण जनान् तत्र पथप्रदर्शनं कुर्वन्ति, मार्गान् उपदिशन्ति। अत एव भगवान् शास्त्रपाणिः इति उच्यते। यदा च रावणादयः कंसादयः हन्तव्याः भवन्ति तदानीं भगवान् शस्त्रपाणिर्भूत्वा अवतरति। अतः शस्त्रपाणिरूपेण स्वयं भगवान् एकहस्तः, अपरेण हस्तेन शास्त्रपाणिश्च भूत्वा भगवान् शास्त्रस्य विलक्षणं महिमानं प्रकाशयति। वयं व्याकरणम् अधीयानाः भवामः। व्याकरणे एकं सूत्रमस्ति, संयोगे गुरु इति। सः योगः, तत् सूत्रं संयोगे सति संयोगे परतः पूर्वस्य लघोः गुरुसंज्ञां विदधाति। यः गुरोः तादृशः महिमा पाणिनिना प्रकाश्यते संयोगे गुरु इति सूत्रेण। तत्र कश्चित् कविः वदति, ह्रस्वोऽपि गुरुतां याति प्रमाणं तत्र पाणिनिः। गुरोः सन्निकर्षेण, गुरोः गुरुपदं सन्निकृष्टमस्ति, प्रत्यासन्नमस्ति इत्यतः लघुरपि वर्णः गुरुसंज्ञकः भवति। अतः यथा तत्र पारसमणिः इति उच्यते, सः मणिः यद्यद् द्रव्यं स्पृशति तत्तद्द्रव्यं स्वर्णं भवति। तथैव गुरोः अनुयोगितया प्रतियोगितया कुतश्चित् वा सम्बद्धः कश्चिदपि जनः सः गुरुत्वं भजते इति गुरोः महिमा अस्माभिः ज्ञातव्यः। भवद्भिः छात्रशब्दनिष्पादने रामचन्द्रवर्यैः प्रोक्तं कथं गुरोः दोषाः छादनीयाः। सर्वेपि मनुष्याः केचन दोषाः भवन्ति, गुणाः वा भवेयुः। तत्र अस्माभिः गुणग्राहैः भाव्यं, तथैव च शास्त्राणां संरक्षणं यथाशक्ति कर्तव्यम् इत्येव विज्ञाप्य, इदं च स्वामी रामानुज संस्कृताध्ययन केन्द्रम् अतिनिपुणतया कर्मणि अस्मिन् प्रवर्ततां भगवान् श्रीहरिः अस्मिन् कर्मणि शुभोदर्कं श्रेयः विदध्यात् इत्येवं कामयमानः एभिरेव वाग्व्यापारैः आत्मानम् अवसायामि। नमो वाकांश्च प्रहिणोमि। नमो नमः। नमो नमः। धन्यवादाः आचार्यवर्येभ्यः। इदानीं कार्यक्रमः अग्रे सरतां प्राप्नुवन् इदानीं प्रस्तुतिक्रमे वयं प्रवेशामः इति। अत्र सर्वसम्प्रथम् अस्माकं वेदविभूषण आशुकविपदेन अलङ्कृतः, बालकविपदेन च अलङ्कृतः श्रीमन्तः दण्डपाणि आचार्यमहाभागाः अत्र सन्ति। यत्ते अस्मान् स्वकीयकविता श्रावणद्वारा अस्मान् आप्लावयन्तु श्रीमन्तः दण्डपाणि आचार्यमहाभागाः। नमो नमः। नमो नमः। ॐ ज्ञानानन्दमयं देवं निर्मलं स्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे। सुदीर्घं कौलिन्यं श्रुतिपथवितानाय निरतं षडाचार्यात् प्राप्तं द्वयमनुवदं श्रीधरगुरोः सठारे रङ्गार्यस्य सवरकृपा प्राप्तमनघं भजेऽहं गोविन्दं गुरुवरगणाग्र्यं कुलपतिं। नमः सर्वेभ्यः उपस्थितेभ्यः मित्रवृन्देभ्यः गुरुवृन्देभ्यश्च। सर्वप्रथमम् अद्य गुरुपूर्णिमा विद्यते, तस्याः शुभकामनाः
सर्वेभ्यः दातुमिच्छामि यत् सर्वेभ्यः गुरुपूर्णिमायाः हार्दिक्य शुभकामनाः। एवं च विशेषतः अस्मिन्नेव दिने कार्यक्रममेव सञ्चालयमानः अस्माकं मित्रवर्यः यः वाग्वर्धीसभां सञ्चालयति तस्मै अपि अहं शुभकामनां दातुम् इच्छामि। पुनश्च अधुना पर्यन्तम् अत्र मान्यानां दिव्यजनानां इदानीं पर्यन्तम् अत्र भाषणं जातं तत्र गुरोः विषये गुरोः महिमा गुरोः स्तवनं गुरोः स्तुतिः एवं च गुरोः तत्र अस्माकं जीवने किं कार्यं भवति गुरुः अस्मान् कथं वा प्रेरयति मनुष्यस्य जीवने गुरुः केन स्वरूपेण च अस्माकं स्तम्भस्वरूपेण भवति इत्यत्र सर्वैः प्रतिपादितं तत् अस्माकं कृते नवीनीकरणम् एवं च तत्र जीवनपर्यन्तमेव आह्लादनपर्यन्तमेव आसीत् इति वयं मन्यामः। तत्र च प्रस्तुतिक्रमे अहम् आहूतः यत् गुरूणां विषये काव्यं वा स्तोत्रं वा गद्यं वा पद्यं वा किमपि अत्र श्रावणीयमिति तत्र समयानुसारम् अहं तत्र एव उपक्रन्तुमिच्छामि। तत्र अस्माकं गुरवः सन्ति तेषामेव विषये यत्किञ्चित् लिखितं विद्यते तदेव अत्र प्रस्तुतीकरोमि। अस्माकं स्वामिनः गोविन्दाचार्यवर्याः तेषां विषये प्रवृत्तिर्कृता विद्यते तदेव अत्र श्रावयामि। ॐ वेद वेदांग वेदांत न्याय शास्त्रार्थकोविदम् अस्मदाचार्यवर्यं श्री गोविन्दार्यं समाश्रये। श्री वेंकटेश कमलाचरणाब्जगर्भ संसद्रसोदयमदोद्धतमुग्धभृङ्गम् श्री श्रीधराय चरण प्रणय प्रवीणम् गोविन्ददेशिकवरं शरणं प्रपद्ये। कौण्डिन्यवंशसहसेरुह बालसूर्यं भीमप्रसादतनयेश्वरं वरिष्ठं सत्याध्वदर्शनपरं परमात्मनिष्ठं गोविन्ददेशिकवरं शरणं प्रपद्ये। बाल्यं स्वकीयमनयत्सविधे गुरूणां श्री श्रीधरार्य विदुषा तद्वाप्तशास्त्रं तद्वाक्य सिन्धुधवलीकृतशास्त्रराशिं गोविन्ददेशिकवरं शरणं प्रपद्ये। बाल्योऽपि यो विविधशास्त्रविदां समग्रे शास्त्राणि सार्थविषयाणि विवेक्ष्यमानः भाति स्म भेषु च शशिवयसः प्रदीप्तो गोविन्ददेशिकवरं शरणं प्रपद्ये। आम्नाय निश्चितपथेन चलन् यतीन्द्र श्रीभाष्यकारवचनं हृदि सन्निवेश्य बाभ्रम्यमाणमनिशं जगतो जयिष्णुं गोविन्ददेशिकवरं शरणं प्रपद्ये। शिष्याय दीयविबुधस्य समस्तदेशे देशान्तरेऽपि निगमागमशास्त्रनिष्ठाः धर्मप्रचारनिरता यद्विराट् प्रतीकाः गोविन्ददेशिकवरं शरणं प्रपद्ये। श्रीभाष्यशास्त्रनिधिगूढनिगूढसार रत्नैः सुसंस्कृतधिया निरतान् अघौखे अस्मादृशान् मृदुमती परिशोधयन्तं गोविन्ददेशिकवरं शरणं प्रपद्ये। दुर्बोध्य शास्त्रबहुलं परिवीक्ष्य पूर्णं हिन्द्या च संस्कृतगिरा सरसं समाजे व्याख्यायितेन विदुषा जनताहिताय गोविन्ददेशिकवरं शरणं प्रपद्ये। श्रीभाष्यकारमुखनिःसृतसद्विशिष्टाद्वैतामृतोदधिनिमग्नविमुग्धभावम् निस्वार्थपाठनपरं शशिसत्प्रकाशं गोविन्ददेशिकमहं शरणं प्रपद्ये। दुर्वादिबौद्धमतकान् हतपूर्णसारान् कृत्वा स्वकीयसुमतं तनुते क्षणेन वेदान्तिनं सकलशास्त्रकथा प्रवीणं गोविन्ददेशिकवरं शरणं प्रपद्ये।
विद्यान् अहं दशसहस्रजनान् विधास्ये लक्ष्यं दृढं च निरचेष्ट तथापि पस्तं पुनः विद्यान् अहं दशसहस्रजनान् विधास्ये लक्ष्यं दृढं च निरचेष्ट तथापि पस्तं तं लक्ष्यलक्षित विलक्षण पुण्यकीर्तिं गोविन्ददेशिकवरं शरणं प्रपद्ये आह्लादिनी ललितकाव्यकलासु धिया धाराधरधवलीकुरुते यदीया तं मन्त्ररत्नपरिनिष्ठितदिव्यभावं गोविन्ददेशिकवरं शरणं प्रपद्ये कामप्रमादमदमन्युसमस्तदोषान् अस्तान् विधाय मनसि प्रणिधाय भक्तिं लोकोपकारनिरतं दयया प्रपूर्णं गोविन्ददेशिकवरं शरणं प्रपद्ये गोविन्ददेशिकवरं शरणं प्रपद्ये तथा सन्धिमः प्रतिकथकमदान्धे भौगविध्वंससिंहम् प्रतिकथकमधान्धे भौगविध्वंससिंहम् अवितनयपटान्तर्मानसं नष्टदोषं हरिनिलयनिवासं शिष्यबुद्धिस्थघोर तिमिरमिहिररूपं तं प्रणौमि प्रणम्रः तिमिरमिहिररूपं तं प्रणौमि प्रणम्रः नमः सर्वेभ्यः इत्युक्त्वा स्वकीयां वाणीं विरमामि धन्यवादः सर्वेभ्यः धन्यवादः। अहं किञ्चित् विवक्ष्यामि एतेषां विषये यत् एते दशमे वयसि एव कवितां कर्तुं प्रारभन्। एतेषां बाल्यकालादेव तत्र उच्यते खलु कवित्व बीजरूपम् आवश्यकमिति काव्यप्रकाशे। तदुक्तरीत्या एतेषां बाल्यकालादेव कवित्वरूप बीजसंस्कारः एतेषु आसीत्। इतः परं दिल्ली विश्वविद्यालयान्तर्गत हंसराज महाविद्यालये BA मध्ये अध्ययनरताः विवक्षगणस्य सञ्चालकाः श्रीमन्तः कुमार आदर्श महाभागाः विनिवेद्यन्ते यत् अत्र आगत्य स्वकीय रचनां प्रस्तुवन्तु इति श्रीमन्तः कुमार आदर्श महाभागाः। नमस्कारः सर्वेभ्यः नमो नमः। अनेक पदं महोदयं प्रयोगं कृतवन्तः एतादृशं तु किञ्चिदपि नास्ति। यदा अहं दण्डपाणि महोदयं श्रुतवान् तर्हि अहं चिन्तितवान् अहं तु किमपि न करोमि। मम प्रवेशः स्नातक मध्ये एव संस्कृतक्षेत्रे जातः। ततः पूर्वे अहं संस्कृतक्षेत्रे न आसम्। अहं तु किञ्चित् अनुष्टुप् छन्दसि एव किञ्चित् प्रयोगं करोमि। तो अहम अधुना श्रोतुम् इच्छामि भ्रातः अधुना जनान् आह्वयन्तु। अहं सर्वान् श्रोतुम् इच्छामि। अन्ते गत्वा यदि अवसरः भविष्यति समयं शेषः भविष्यति तर्हि अहम् एकं वा द्वौ अनुष्टुप् स्वनिर्मितं श्रावयिष्यामि। अधुना अहं श्रवणस्य किम् आनन्दं स्वीकर्तुम् इच्छामि इति। धन्यवादः। नमो नमः। इदानीं विनिवेद्यन्ते यत् धर्मागम विभाग संस्कृत विद्याधर्म संकाय हिंदू विश्वविद्यालयतः वाराणसी तत्र शोधछात्रत्वेन वर्तमानाः आचार्य अम्बिकेश दुबे महाभागाः विनिवेद्यन्ते यत् अत्र आगत्य स्वकीयं विचारं प्रस्तुवन्तु इति। आचार्य अम्बिकेश दुबे महाभागाः ते न सन्ति वा? अस्तु तर्हि अग्रे गच्छामः। इतः परं श्री रामानुज संस्कृत महाविद्यालय वाराणसीतः शास्त्री अन्तिमवर्षे अध्ययनरताः श्रीमन्तः रवीन्द्रमिश्र महाभागाः सन्ति। ते स्वकीयं रचनां प्रस्तुवन्तु इति। रवीन्द्रमिश्र महाभागाः। नमो नमः। नमो नमः। नमो नमः। गुरुवंदना अहम बदामी। तुमको कोटि प्रणाम गुरुवर, तुमको कोटि प्रणाम। तुम हो ईश समान गुरुवर,
तुमको कोटि प्रणाम। मातु पिता सम तुम हो मेरे, मैं आबोध नदान। शरण में हूँ मैं आत्मीय मेरे, सर्वज्ञ तुम हो महान। तुमको कोटि प्रणाम गुरुवर, तुमको कोटि प्रणाम। जग के अंधियारे में भटका, राही मैं अनजान। उज्ज्वल पथ पर मुझे चलाना, दे आमोघ दिव्य ज्ञान। तुमको कोटि प्रणाम गुरुवर, तुमको कोटि प्रणाम। नमो नमः सर्वेभ्यः। पाणि विराम। धन्यवादाः। इतः परं अहं शिवा एवं शिक्षा इति भगिनीद्वयं वर्तते। अहं ताभ्यां विनिवेदयामि यत् ते अत्र आगत्य स्वकीयां रचनां प्रस्तुवोत् इति। शिवा एवं शिक्षा मिश्राः अत्र न सन्ति वा? सर्वेभ्यः नमो नमः। नमो नमः। है प्रार्थना गुरुदेव से, यह स्वर्ग संसार हो, अति उच्चतम जीवन बने, परमार्थ में व्यवहार हो। ना हम रहे अपने लिए, हमको सभी से गर्ज है। गुरुदेव यह आशीष दे, जो सोचने का फर्ज है। हम हो पुजारी तत्व के, गुरुदेव के आदेश के, सच प्रेम के, नित नेम के, सद्धर्म के, सत्कर्म के। हो चीड़ झूठी राह की, अन्याय के अभिमान की, सेवा करन को दास की, परवाह नहीं वो जान की। छोटे न हो हम बुद्धि से, हो विश्व में से ईश में, हो राम में और कृष्ण में, जगदेव में जगदीश में। हर इंद्रियों पर ताव कर, हम वीर हो अति धीर हो, उज्ज्वल रहे शर से सदा, निज धर्म रत खंभीर हो। अति शुद्ध हो आचार से, तन मन हमारा सर्वदा, अध्यात्म की शक्ति हमें पल भी नहीं कर दे जुदा। इस अमर आत्मा का हमें हर श्वास भर में गम रहे। घर मौत भी आ गई, सुख दुख हमसे सम रहे। गौ माता की परम कृपा से, सुख समृद्धि का बसेरा। गोधन से दुख दरिद्र भागे, सब ग्रंथों का सार घनेरा।
सर्वेभ्यः गुरुपूर्णिमायाः शुभकामनाः। धन्यवादाः सर्वेभ्यः। इदानीं प्रार्थयामि आरती शाक्य सुश्री आरती शाक्य महाभागाः सन्ति श्रीगङ्गानगरं राजस्थानतः। ते अत्र सन्ति वा? अस्तु, इदानीम् अपूर्वमिश्रः केन्द्रीयसंस्कृतविश्वविद्यालयतः शास्त्रीकक्षायां समुत्तीर्य इदानीम् अल्लाहाबादविश्वविद्यालये MA प्रथमवर्षे अध्ययनरताः श्रीमन्तः अपूर्वमिश्रमहाभागाः ते सन्ति वा अत्र? अस्तु, समयाभावेन इतः परं कार्यक्रमस्य समापनं प्रति अयं कार्यक्रमः समाप्तिं प्रति गच्छन् वर्तते। अस्मिन् कार्यक्रमे अध्यक्षपदम् अलङ्कुर्वद्भ्यः डॉक्टर श्री यतिराजमहाभागेभ्यः भूरिशः धन्यवादाः यत्ते अत्र आगत्य अमूल्यान् समयान् अस्मभ्यम् अददन् एवं च अस्य कार्यक्रमस्य सारस्वततिथिं पदम् अलङ्कुर्वद्भ्यः श्रीमद्भ्यः रामचन्द्र रेग्मिवर्येभ्यः धन्यवादान् ज्ञापयामि। कार्तज्ञं च प्रकटयामि यत् ते स्वकीयान् अमूल्यान् समयान् अस्मभ्यं प्राददन् इति। इतः परम् अस्य कार्यक्रमस्य समापनं शान्तिपाठद्वारा वयं कुर्मः इति धिया शान्तिपाठं कुर्मः। हरिः ओम सहनाववतु सहनौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ओम शान्तिः शान्तिः शान्तिः। सर्वेभ्यः धन्यवादाः। हम एका सूचना वर्तते समेभ्यः यत् इयं सभा तु गुरुपूर्णिमा विशेषिका सभा अभूत्, किन्तु इतः परं प्रत्येकम् अमावास्यायां पूर्णिमायां च इयं सभा वाग्वर्धकत्वेन अथवा बुद्धिवर्धकत्वेन अथवा वाक्कौशल बुद्धिकौशल वर्धन हेतुका इयं सभा वर्तते। यः कश्चिदपि छात्रः छात्रा वा स्वकीयं शास्त्रीयविषयं प्रस्तोतुं शक्नोति, यत् पठितविषयान् प्रस्तोतुं शक्नोति। यथा कश्चित् लौकिकविषयः मास्तु, यथा साहित्यदर्पणानुसारेण लक्षणानिरूपणं, वैयाकरणभूषणानुसारेण धात्वर्थनिरूपणम् इत्यादिकाः विषयाः भवद्भिः प्रस्तोतुं शक्याः अस्यां सभायाम् अथवा इतः परं जायमानासु सभासु एतादृशाः विषयाः भवद्भिः प्रस्तोतुं शक्याः इत्युक्त्वा स्ववाणीं विरमामि। सर्वेभ्यः गुरुपूर्णिमायाः हार्दाः मनोगताः शुभाः कामनाः विलसन्तु इति। सर्वेभ्यः धन्यवादाः यत् अडियन् सर्वेभ्यः धन्यवादाः। नमो नमः। जय श्रीमन्नारायण। श्रीमते रामानुजाय नमः।